ज्ञातव्यं चेत् इयं सभा वारं वारं अस्माभिः सञ्चालितव्या। अनन्तरम् अस्माकं चरित्र इतिहास विषयाणाम् अवगमनाय अपि, अनन्तरं तस्य तस्य मार्ग अनुयायीनां तत्तद्विषये अनुयायीनां विषये दृढीकरणं, ये तत्र केवलं नाममात्रेण सत्कारयोग्या एव सन्ति तादृशानां विषये सद्गुणसम्पत्तिः तत्र स्थापितव्या चेत् दृढीकरणाय तेषां तेषां मतानां वास्तविकतत्त्वानां प्रतिपादनं बोधनं विस्तारादि कार्यक्रमाः अस्माभिः सञ्चालितव्याः। अनन्तरं किञ्चित् वच्मि, यदि तत्र गृहे न कोऽपि अस्ति चेत् गृहं तु तत्र मूषिकाणां मूर्णनाभिप्रभृतीनाम् आलयो भवेत्, अनन्तरं संवत्सरानन्तरं तत् पैशाचभूतप्रेतानामपि आलयो भवेत्। एवं वास्तविक अद्वैतद्वैतवेदान्त सयोग्यमतानां प्रचारः न क्रियते चेत् तत् कुमतानां विमतानाम् आलयो भवेत् समाजः इति विषयः। अत एव सस्यस्य अभावे यथा कक्षाणां प्रसरस्तम्भात्मकानां कक्षाणां प्रजननं वृद्धिश्च सञ्जायते कृषिक्षेत्रे, तद्वत् समाजेपि समाजक्षेत्रेपि एतादृशानां वेदवैदिकन्यायानुगुणन्यायानुरूपस्वरूपानुरूपमार्गाणाम् अभावे विमतानां कुमतानां अवैदिकानां दूरीकार्याणां मतानां प्राबल्यं प्रवृद्धिः सञ्जायते। अधुना तु जायमानः विद्यते किल, तेषां खण्डनाय सत्यमतानां प्रकटीकरणम् अस्माभिः कार्यम् इति अनेन कारणेनैव अस्माभिः वाक्यार्थसभा अत्र सञ्चालिता। अत एव इतः परं यद्यत् तत्र भाषितमस्ति, यद्यत् तत्र व्याख्यातमस्ति, सर्वेषां विषयाणां समग्रप्रकाशनं भवेत्। एवं तत्र चलनछायागृहिणी अत्र संस्थापिता यद्वारा तत्र गृह्यते, परन्तु शब्दमात्रेण श्रुत्वा तावती तितीक्षा तु अधुना तु नास्ति, सर्वे तत्र धावन्तः सन्ति किल, पद्भ्यां पद्भ्यां यः गच्छति न कोऽपि गच्छति पद्भ्याम्, अधुना तु सर्वे तत्र प्लवन्तः सन्ति। अत एव तादृशे अस्मिन् घोरे कलियुगे यदि तत्र प्रकाशनरूपेण आङ्ग्लभाषायामपि विलिख्य तस्यां संस्कृतभाषायामपि विलिख्य किं किं तत्र उक्तं किं वक्तव्यं तस्मिन् विषये भवताम् अभिप्रायादिकं अभिप्रायादिकं भवन्तः विवर्णयन्तु वदन्तु इत्यादिकं, तेषामपि कश्चन यदि भागः दीयते तेषामपि तत्र प्रोत्साहनकरौ तत् भवति कार्यक्रमः। इतः परम् एवं भवतु इति सम्प्रार्थ्य इतः परम् अस्माकं संस्थाद्वारा यदि मासिककार्यक्रमः इतः परं तत् साप्ताहिककार्यक्रमो वा दैनिककार्यक्रमो वा तत् शनैः शनैः अस्माभिः परिकल्प्य भगवतः विष्णोः सत्यसङ्कल्पस्य अनुग्रहकटाक्षेण गुरोः कटाक्षेण च प्रभविष्यति इत्युक्त्वा चेतनानां सर्वेषां भक्तानां हृत्सु भ्रममाणं रमया रममाणं हरिं पुरुषोत्तमं स्मृत्वा नत्वा विरमामः। नारायण नारायण।